श्रीगणेशाय नमः। अथ श्री ऋणहर्ता गणेशस्तोत्रम्। कैलासपर्वते रम्ये शम्भुं चन्द्रार्धशेखरम् षडाम्राय समायुक्तम् पप्रच्छ नगकन्यका। पार्वत्युवाच देवेश परमेशाना सर्वशास्त्रार्थपारग उपायं ऋणनाशस्य कृपया वद साम्प्रतम्। श्रीशिवः सम्यक् पृष्टां त्वया भद्रे लोकानां हितकाम्यया तत्सर्वं सम्प्रवक्ष्यामि सावधानानावधारय। ॐ अस्य श्री ऋणहर महागणपतिस्तोत्रस्य सदाशिवऋषिः अनुष्टुप् छन्दः। श्री ऋणहर महागणपतिर्देवता ग्लौं बीजं गः शक्तिः गौं कीलकं मम ऋणनाशने जपे विनियोगः। ॐ गणेश अंगुष्ठाभ्यां नमः। ऋणं चिन्धितर्जनीभ्यां नमः। वरेण्यां मध्यमाभ्यां नमः। हुं अनामिकाभ्यां नमः। नमः कनिष्ठिकाभ्यां नमः। फट् करतलकरपृष्ठाभ्यां नमः। ध्यानम् सिन्दूरवर्णं द्विभुजं गणेशं लम्बोदरं पद्मदले निविष्टम् ब्रह्मादिदेवैः परिसेव्यमानम् सिद्धैर्युतं तं प्रणमामि देवम्। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। फडन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेश ऋणं चिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः
पुरश्चरणमीडितम् सहस्रावर्तनात् सम्यक् षण्मासाम् प्रियताम् व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीडितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वम् शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वम् कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीडितम् सहस्रावर्तनात् सम्यक् षण्मासाम् प्रियताम् व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसङ्ख्याभिः पुरश्चरणमीडितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वम् शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वम् कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः
ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम्। एकवारं पठे नित्यं वर्षमेकां समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितम्। सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम्। लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम्। एकवारं पठे नित्यं वर्षमेकां समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यां हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितम्। सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्।
बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये
सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकां समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः। सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकां समाहितः। दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः। 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः
पुरश्चरणमीरितम् लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्ष्यमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं
पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकां समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकां समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात्
भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः सृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे
पालनाय च तपसाम् विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकां समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक् पूजितः फलसिद्धये। सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे। इदं ऋणहरं स्तोत्रम् तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकां समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत्। पठन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः। ॐ गणेशऋणं छिन्धि वरेण्यं हुं नमः फट्। इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत्। बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत्। अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात्। भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः दृष्ट्यादौ ब्रह्मणा सम्यक्
पूजितः फलसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे त्रिपुरस्य वधात् पूर्वं शम्भुना सम्यगर्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे हिरण्यकश्यपादीनां वधार्थे विष्णुनार्चितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे महिषस्य वधे देव्या गणनाथः प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे तारकस्य वधात् पूर्वं कुमारेण प्रपूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे भास्करेण गणेशो हि पूजितस्य स्वसिद्धये सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे शशिनां कान्तिवृद्ध्यर्थं पूजितो गणनायकः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे पालनाय च तपसां विश्वामित्रेण पूजितः सदैव पार्वतीपुत्रः ऋणनाशं करोतु मे इदं ऋणहरं स्तोत्रं तीव्रदारिद्र्यनाशनम् एकवारं पठे नित्यं वर्षमेकं समाहितः दारिद्र्यं दारुणं त्यक्त्वा कुबेरसमतां व्रजेत् फडन्त्योऽयं महामन्त्रः सार्धपञ्चदशाक्षरः ॐ गणेश ऋणं छिन्धि वरेण्यं हुं नमः फट् इमं मन्त्रं पठेदन्ते ततश्च शुचिभावनः 21 संख्याभिः पुरश्चरणमीरितम् सहस्रावर्तनात् सम्यक् षण्मासं प्रियतां व्रजेत् बृहस्पतिर्समो ज्ञानी धने धनपतिर्भवेत् अस्यैवायुतसंख्याभिः पुरश्चरणमीरितम् लक्षमावर्तनात् सम्यक् वाञ्छितं फलमवाप्नुयात् भूतप्रेतपिशाचानां नाशनं स्मृतिमात्रतः।